भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य एकविंशः पाठः। एकविंशः अकारान्तः पुल्लिङ्गः एकविंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनम्। एकविंशः विशेषणं पाठः विशेष्यः। एकश्च विंशतिश्च एकविंशतिः एकविंशतेः पूर्णः एकविंशः। 21वां पाठ भुजङ्गमसख्यं। भुजङ्गमसख्यम् अकारान्तः नपुंसकलिङ्ग भुजङ्गमसख्य शब्दः प्रथमा विभक्तिः एकवचनं। भुजङ्गमस्य सख्यं भुजङ्गमसख्यं। सांप की मित्रता। पुरा किल पुत्रवत्सला काचिद्वनिता अवसद एकस्मिन् क्षेत्रे। पुरा अव्ययः किल अव्ययः पुत्रवत्सला आकारान्तः स्त्रीलिङ्गः पुत्रवत्सला शब्दः प्रथमा विभक्तिः एकवचनं। काचित् अव्ययः वनिता आकारान्तः स्त्रीलिङ्गः वनिता शब्दः प्रथमा विभक्तिः एकवचनं। एकस्मिन् सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं। क्षेत्रे अकारान्तः नपुंसकलिङ्ग क्षेत्रशब्दः सप्तमी विभक्तिः एकवचनं। प्राचीन काल में पुत्र से प्रेम करने वाली कोई स्त्री एक क्षेत्र में निवास किया। त्रिवर्षदेशीयस्तस्याः कुमारः क्रीडापरः सदा खेलन्नास्ते गोवत्सैरजाशिशुभिः खगशावैश्च। त्रिवर्षदेशीयः अकारान्तः पुल्लिङ्गः त्रिवर्षदेशीय शब्दः प्रथमा विभक्तिः एकवचनं। तस्याः सर्वनाम स्त्रीलिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं। क्रीडापरः अकारान्तः पुल्लिङ्गः क्रीडापरशब्दः प्रथमा विभक्तिः एकवचनं। सदा अव्ययः खेलन् तकारान्तः पुल्लिङ्गः खेलत् शब्दः प्रथमा विभक्तिः एकवचनम्। आस्ते असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं। गोवत्सैः अकारान्तः पुल्लिङ्गः गोवत्सशब्दः तृतीया विभक्तिः बहुवचनम्। अजाशिशुभिः उकारान्तः पुल्लिङ्गः अजाशिशुशब्दः तृतीया विभक्तिः बहुवचनं। खगशावैः अकारान्तः पुल्लिङ्गः खगशावशब्दः तृतीया विभक्तिः बहुवचनं। त्रिवर्षदेशीयः विशेषणं कुमारः विशेष्यः। क्रीडापरः विशेषणं खेलन् विशेषणं। क्रीडापरं यस्य सः क्रीडापरः। गोः वत्सः गोवत्सः तैः गोवत्सैः। अजायाः शिशुः अजाशिशुः तैः अजाशिशुभिः। खगस्य शावः खगशावः तैः खगशावैः। 3 वर्ष का उसका क्रीड़ाप्रिय कुमार सदा गाय के बछड़ों से बकरियों के बच्चों से पक्षियों के शावकों से खेलता हुआ होता है। भोजन समयेपि न तिष्ठति स एकस्मिन् स्थाने। भोजन समये अकारान्तः पुल्लिङ्गः भोजन समय शब्दः सप्तमी विभक्तिः एकवचनम्। अपि अव्ययः न अव्ययः तिष्ठति स्थागतिनिवृत्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम्। एकस्मिन् सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं। स्थाने अकारान्तः नपुंसकलिङ्ग स्थानशब्दः सप्तमी विभक्तिः एकवचनं। भोजनस्य समयः भोजनसमयः तस्मिन् भोजनसमये। भोजन के समय भी वह एक स्थान पर नहीं रुकता है। खाद्यपात्रं गृहीत्वा बहिर्गच्छति निकुञ्जं तत्र च भुङ्क्ते मित्रैः सह। खाद्यपात्रम् अकारान्तः नपुंसकलिङ्ग खाद्यपात्रशब्दः द्वितीया विभक्तिः एकवचनं। गृहीत्वा अव्ययः बहिः अव्ययः गच्छति गम्लरि गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। निकुञ्जम् अकारान्तः पुल्लिङ्गः निकुञ्जशब्दः द्वितीया विभक्तिः एकवचनं। तत्र अव्ययः च अव्ययः भुङ्क्ते भुजपालनाभ्यवहारयोः धातुः लट्लकार प्रथमपुरुषः एकवचनं। मित्रैः अकारान्तः नपुंसकलिङ्ग मित्रशब्दः तृतीया विभक्तिः बहुवचनं। सः अव्ययः। खाद्यस्य पात्रं खाद्यपात्रं तत् खाद्यपात्रं। खाने के पात्र को लेकर बाहर लता मंडप जाता है और वहाँ मित्रों के साथ बैठकर खाता है।
अथ कदाचित् स बालको मातरम् अवदत्। अथ अव्ययः कदाचित् अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं बालकः अकारान्तः पुल्लिंगः बालकशब्दः प्रथमा विभक्तिः एकवचनं मातरं ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः द्वितीया विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। किसी समय वह बालक माता से बोला, अयि अम्ब नवीनः खलु कोऽपि वयस्यो मया सह आगच्छति सम्प्रति भोजनाय। अयि अव्ययः अम्ब अव्ययः नवीनः अकारान्तः पुल्लिङ्गः नवीनशब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः वयस्यः अकारान्तः पुल्लिङ्गः वयस्य शब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं सः अव्ययः आगच्छति आङ्पूर्वक गमलरि गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं सम्प्रति अव्ययः भोजनाय अकारान्तः नपुंसकलिङ्ग भोजनशब्दः चतुर्थी विभक्तिः एकवचनम्। नवीनः कः विशेषणे वयस्यः विशेष्यः। हे माँ, कोई नया मित्र मेरे साथ अब भोजन के लिए आता है। अतीव मसृणं चित्रितं च तस्यांगं मनोहरं च वदनम्। अतीव अव्ययः मसृणम् अकारान्तः नपुंसकलिङ्ग मसृणशब्दः प्रथमा विभक्तिः एकवचनं चित्रितम् अकारान्तः नपुंसकलिङ्ग चित्रितशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनम् अङ्गम् अकारान्तः नपुंसकलिङ्ग अङ्गशब्दः प्रथमा विभक्तिः एकवचनं मनोहरम् अकारान्तः नपुंसकलिङ्ग मनोहरशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः वदनम् अकारान्तः नपुंसकलिङ्ग वदनशब्दः प्रथमा विभक्तिः एकवचनम्। मसृणं चित्रितं विशेषणे अंगम विशेष्यः मनोहरं विशेषणं वदनं विशेष्यः। उसका अंग बहुत ही चिकना और रंग बिरंगा और उसका मुख सुंदर है। तदर्थे प्रयच्छ किंचिदधिकं क्षीरम्। तदर्थे अव्ययः प्रयच्छ प्रपूर्वक दान दाने धातुः लोट्लकार मध्यमपुरुषः एकवचनं किंचित अव्ययः अधिकम् अकारान्तः नपुंसकलिङ्ग अधिकशब्दः द्वितीया विभक्तिः एकवचनं क्षीरम् अकारान्तः नपुंसकलिङ्ग क्षीरशब्दः द्वितीया विभक्तिः एकवचनं किंचित अधिकं विशेषणे क्षीरं विशेष्यः। उसके लिए कुछ अधिक दूध दो। तदेव बहु रोचते तस्मै इति। तद सर्वनाम नपुंसकलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः बहु अव्ययः रोचते रुचदीप्ता वभिप्रीतौ च धातुः लट्लकार प्रथमपुरुषः एकवचनं तस्मै सर्वनाम पुल्लिङ्ग तत्शब्दः चतुर्थी विभक्तिः एकवचनम् इति अव्ययः। वह ही उसको बहुत अच्छा लगता है। तदाकर्ण्य सा नारी सकतूहूलम् अगदत्। तत् सर्वनाम नपुंसकलिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम् आकर्ण्य अव्ययः सा सर्वनाम स्त्रीलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं नारी ईकारान्तः स्त्रीलिङ्गः नारी शब्दः प्रथमा विभक्तिः एकवचनं सकुतूहलम् अव्ययः अगदत् गदव्यक्तायां वाचि धातुः लङ्लकार प्रथमपुरुषः एकवचनं सा विशेषणं नारी विशेष्यः। कुतूहलेन सह सकुतूहलम् उसको सुनकर वह स्त्री आश्चर्य से बोली नैतद्वत्स युक्तं ते सर्वेभ्यः भक्ष्य प्रदानम्। न अव्ययः एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं वत्स अकारान्तः पुल्लिङ्गः वत्सशब्दः संबोधन प्रथमा विभक्तिः एकवचनं युक्तम् अकारान्तः नपुंसकलिङ्ग युक्तशब्दः प्रथमा विभक्तिः एकवचनं ते सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं सर्वेभ्यः सर्वनाम पुल्लिङ्ग सर्वशब्दः
चतुर्थी विभक्ति बहुवचनं भक्ष्यप्रदानम् अकारान्तः नपुंसकलिङ्ग भक्ष्यप्रदानशब्दः प्रथमा विभक्तिः एकवचनम् एतत् विशेषणं युक्तं विशेष्यः भक्ष्यस्य प्रदानं भक्ष्यप्रदानम् हे वत्स तेरा सबको खाने के पदार्थ देना यह युक्त नहीं। न वयं खलु धनिकाः न अव्ययः वयं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः बहुवचनं खलु अव्ययः धनिकाः अकारान्तः पुल्लिङ्गः धनिक शब्दः प्रथमा विभक्तिः बहुवचनं हम धनिक नहीं इत्युक्त्वा पुत्रप्रेम्णा मोहितया तया अधिकं क्षीरं दत्तमेव। इति अव्ययः उक्त्वा अव्ययः पुत्रप्रेम्णा नकारान्तः पुल्लिङ्गः पुत्रप्रेमन् शब्दः तृतीया विभक्तिः एकवचनं मोहितया आकारान्तः स्त्रीलिङ्गः मोहिता शब्दः तृतीया विभक्तिः एकवचनं तया सर्वनाम स्त्रीलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनम् अधिकम् अकारान्तः नपुंसकलिङ्ग अधिकशब्दः प्रथमा विभक्तिः एकवचनं क्षीरम् अकारान्तः नपुंसकलिङ्ग क्षीरशब्दः प्रथमा विभक्तिः एकवचनं दत्तम् अकारान्तः नपुंसकलिङ्ग दत्तशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः अधिकं विशेषणं क्षीरं विशेष्यः पुत्रस्य प्रेम पुत्रप्रेम तेन पुत्रप्रेम्णा ऐसा बोलकर पुत्र प्रेम से मोहित उसके द्वारा अधिक दूध दिया ही गया। तदादाय निकुंजं प्रयातः स कुमारः सहर्षं प्लवनमय्यैव गत्या तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनम् आदाय अव्ययः निकुंजम् अकारान्तः पुल्लिङ्गः निकुंज शब्दः द्वितीया विभक्तिः एकवचनं प्रयातः अकारान्तः पुल्लिङ्गः प्रयात शब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं कुमारः अकारान्तः पुल्लिङ्गः कुमार शब्दः प्रथमा विभक्तिः एकवचनं सहर्षम् अव्ययः प्लवनमय्या आकारान्तः ईकारान्तः स्त्रीलिङ्गः प्लवनमयी शब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः गत्या इकारान्तः स्त्रीलिङ्गः गतिशब्दः तृतीया विभक्तिः एकवचनम् सः विशेषणं कुमारः विशेष्यः प्लवनमय्या विशेषणं गत्या विशेष्यः वह कुमार उसको लेकर प्रसन्नता से कूदती हुई गति से लता मंडप गया। अनंतरम सा ललना अचिंतयत् अनंतरम अव्ययः सा सर्वनाम स्त्रीलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं ललना आकारान्तः स्त्रीलिंगः ललना शब्दः प्रथमा विभक्तिः एकवचनम् अचिंतयत् चिति संज्ञाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं सा विशेषणं ललना विशेष्यः। बाद में उस स्त्री ने सोचा ननु द्रक्ष्याम्यद्य कथं मे वत्सः भुङ्क्ते वयस्य हि सः ननु अव्ययः द्रक्ष्यामि दृशिर् प्रेक्षणे धातुः लृट् लकार उत्तमपुरुषः एकवचनम् अद्य अव्ययः कथम् अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं वत्सः अकारान्तः पुल्लिङ्गः वत्स शब्दः प्रथमा विभक्तिः एकवचनं भुङ्क्ते भुजपालनाभ्यवहारयोः धातुः लङ् लट् लकार प्रथमपुरुषः एकवचनं वयस्यैः अकारान्तः पुल्लिङ्गः वयस्य शब्दः तृतीया विभक्तिः बहुवचनं सः अव्ययः। आज मैं देखती हूँ कि मेरा पुत्र मित्रों के साथ कैसे खाता है। कीदृशश्चासौ नूतनः सहचर इति कीदृशः अकारान्तः पुल्लिङ्गः कीदृश शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः असौ सर्वनाम पुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं नूतनः अकारान्तः पुल्लिङ्गः नूतन शब्दः प्रथमा विभक्तिः एकवचनं सहचरः अकारान्तः पुल्लिङ्गः सहचर शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। कीदृशः असौ विशेषणे नूतनः विशेष्यः और वह नया मित्र कैसा है ऐसा। ततः असौ निभृतं मंदं मंदं पदानि क्षिपन्ति तत्रागच्छत् ततः अव्ययः असौ
सर्वनाम स्त्रीलिंग अदस् शब्दः प्रथमा विभक्ति एकवचनं निभृतम् अव्ययः मन्दम् अव्ययः पदानि अकारान्तः नपुंसकलिंग पदशब्दः द्वितीया विभक्तिः बहुवचनं क्षिपन्ति ईकारान्तः स्त्रीलिंगः क्षिपन्ति शब्दः प्रथमा विभक्तिः एकवचनं तत्र अव्ययः अगच्छत् गमलरे गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। उसके बाद वह चुपचाप कदमों को धीरे धीरे रखती हुई वहां गई। कस्यचित् तरोः पृष्ठतः स्थित्वा यावत् सा तनयम् अवलोकयति तावद् अकस्मात् भीतिग्रस्ता अकम्पत। कस्यचित् अव्ययः तरोः उकारान्तः पुल्लिङ्गः तरुशब्दः षष्ठी विभक्तिः एकवचनं पृष्ठतः अव्ययः स्थित्वा अव्ययः यावत् अव्ययः सा सर्वनाम स्त्रीलिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं तनयम् अकारान्तः पुल्लिङ्गः तनयशब्दः द्वितीया विभक्तिः एकवचनं अवलोकयति अवपूर्वक लोकृदर्शने धातुः लट् लकार प्रथमपुरुषः एकवचनं तावत् अव्ययः अकस्मात् अव्ययः भीतिग्रस्ता आकारान्तः स्त्रीलिंगः भीतिग्रस्ता शब्दः प्रथमा विभक्तिः एकवचनं अकम्पत कपिचलने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। किसी वृक्ष के पीछे खड़े होकर जैसे ही वह पुत्र को देखती है वैसे ही अकस्मात भयभीत होकर कांपी। केनापि भीषणेन दृश्येन जातं रोमांचितं घर्माकुलं च तस्याः शरीरं म्लानं च वदनं। केन सर्वनाम नपुंसकलिंग किं शब्दः तृतीया विभक्तिः एकवचनम् अपि अव्ययः भीषणेन अकारान्तः नपुंसकलिंग भीषण शब्दः तृतीया विभक्तिः एकवचनं दृश्येन अकारान्तः नपुंसकलिंग दृश्य शब्दः तृतीया विभक्तिः एकवचनं जातम् अकारान्तः नपुंसकलिंग जात शब्दः प्रथमा विभक्तिः एकवचनं रोमांचितम् अकारान्तः नपुंसकलिंग रोमांचित शब्दः प्रथमा विभक्तिः एकवचनं घर्माकुलम् अकारान्तः नपुंसकलिंग घर्माकुल शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं शरीरम् अकारान्तः नपुंसकलिंग शरीर शब्दः प्रथमा विभक्तिः एकवचनं म्लानम् अकारान्तः नपुंसकलिंग म्लान शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः वदनम् अकारान्तः नपुंसकलिंग वदन शब्दः प्रथमा विभक्तिः एकवचनं। केन भीषणेन विशेषणे दृश्येन विशेष्यः जातं रोमांचितं घर्माकुलं विशेषणानि शरीरं विशेष्यः म्लानं विशेषणं वदनं विशेष्यः। किसी भयंकर दृश्य से उसका शरीर रोमांचित और पसीने से युक्त हुआ और मुख मुरझाया। तस्य कुमारस्य पुरतो फणामुद्धृत्य दोलायते स्म महान् भुजङ्गः। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं कुमारस्य अकारान्तः पुल्लिंगः कुमारशब्दः षष्ठी विभक्तिः एकवचनं पुरतः अव्ययः फणाम् आकारान्तः स्त्रीलिंगः फणाशब्दः द्वितीया विभक्तिः एकवचनं उद्धृत्य अव्ययः दोलायते दुल उत्क्षेपे धातुः लट् लकार प्रथमपुरुषः एकवचनं स्म अव्ययः महान् तकारान्तः पुल्लिंगः महत् शब्दः प्रथमा विभक्तिः एकवचनं भुजङ्गः अकारान्तः पुल्लिंगः भुजङ्गशब्दः प्रथमा विभक्तिः एकवचनं तस्य विशेषणं कुमारस्य विशेष्यः महान् विशेषणं भुजङ्गः विशेष्यः। उस कुमार के आगे बड़ा सांप फन फैलाकर झूल रहा था। मुहुर्मुहुर् असौ बालकः तस्य पुरतो हस्तं प्रासारयत् तस्माद्धस्तपुटाच्च दुग्धमपिबत् स उरगः। मुहुर्मुहुर् अव्ययः असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं बालकः अकारान्तः पुल्लिंगः बालकशब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं पुरतः अव्ययः हस्तम् अकारान्तः पुल्लिंगः हस्तशब्दः द्वितीया विभक्तिः एकवचनं प्रासारयत् प्रपूर्वक श्रीगतौ धातुः निजन्त लङ्लकार प्रथमपुरुषः एकवचनं तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं हस्तपुटात् अकारान्तः नपुंसकलिंग हस्तपुटशब्दः पंचमी विभक्तिः एकवचनं च अव्ययः दुग्धम् अकारान्तः नपुंसकलिंग दुग्धशब्दः
द्वितीया विभक्तिः एकवचनम् अपिबत्। पापाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनम् उरगः अकारान्तः पुल्लिङ्गः उरगशब्दः प्रथमा विभक्तिः एकवचनम्। असौ विशेषणं बालकः विशेष्यः। तस्मात् विशेषणं हस्तपुटात् विशेष्यः। सः विशेषणम् उरगः विशेष्यः। हस्तयोः पुटं हस्तपुटं। तस्मात् हस्तपुटात्। उरसा गच्छति इति उरगः। वह बालक उसके आगे बार बार हाथ फैलाया और उस हाथ की अंजलि से वह सांप दूध पिया। ततः सः कुमारस्तं तृणखण्डेन लीलया अताडयत्। दूरमपसर इत्यवदत्। स्वयं च किञ्चिदपिबत्। ततः अव्ययः सः सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं तृणम् अकारान्तः नपुंसकलिङ्ग तृणखण्डेन अकारान्तः पुल्लिङ्गः तृणखण्डशब्दः तृतीया विभक्तिः एकवचनं लीलया आकारान्तः स्त्रीलिङ्गः लीलाशब्दः तृतीया विभक्तिः एकवचनम् अताडयत्। तडिताडने धातुः लङ् लकार प्रथमपुरुषः एकवचनं दूरम् अकारान्तः नपुंसकलिङ्ग दूरशब्दः द्वितीया विभक्तिः एकवचनम् अपसर। अपपूर्वक श्रीगतौ धातुः लोट् लकार मध्यमपुरुषः एकवचनम् इति अव्ययः अवदत्। वदव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं स्वयम् अव्ययः च अव्ययः किञ्चित् अव्ययः अपिबत्। पापाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः विशेषणं कुमारः विशेष्यः। उसके बाद वह कुमार उसको घास के तिनके से सरलता से मारा। दूर हट ऐसा बोला और स्वयं थोड़ा दूध पिया। घटिकार्धपर्यन्तम् एष भोजनक्रमो अवर्तत। घटिकार्धपर्यन्तम् अकारान्तः पुल्लिङ्गः घटिकार्धपर्यन्तशब्दः द्वितीया विभक्तिः एकवचनम् एषः सर्वनामपुल्लिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं भोजनक्रमः अकारान्तः पुल्लिङ्गः भोजनक्रमशब्दः प्रथमा विभक्तिः एकवचनम् अवर्तत। वृत्तिवर्तने धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। एषः विशेषणं भोजनक्रमः विशेष्यः। आधे घंटे तक यह भोजनक्रम चला। तस्मिन् समये भयाभिभूतं तस्याः वनितायाः हृदयं स्तिमितः श्वासः घनीभूतं च रुधिरमासीत्। तस्मिन् सर्वनामपुल्लिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं समये अकारान्तः पुल्लिङ्गः समयशब्दः सप्तमी विभक्तिः एकवचनं भयाभिभूतम् अकारान्तः नपुंसकलिङ्ग भयाभिभूतशब्दः प्रथमा विभक्तिः एकवचनं तस्याः सर्वनाम स्त्रीलिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं वनितायाः आकारान्तः स्त्रीलिङ्गः वनिताशब्दः षष्ठी विभक्तिः एकवचनं हृदयम् अकारान्तः नपुंसकलिङ्ग हृदयशब्दः प्रथमा विभक्तिः एकवचनं स्तिमितः अकारान्तः पुल्लिङ्गः स्तिमितशब्दः प्रथमा विभक्तिः एकवचनं श्वासः अकारान्तः पुल्लिङ्गः श्वासशब्दः प्रथमा विभक्तिः एकवचनं घनीभूतम् अकारान्तः नपुंसकलिङ्ग घनीभूतशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः रुधिरम् अकारान्तः नपुंसकलिङ्ग रुधिरशब्दः प्रथमा विभक्तिः एकवचनम् आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तस्मिन् विशेषणं समये विशेष्यः। भयाभिभूतं विशेषणं हृदयं विशेष्यः। स्तिमितः विशेषणं श्वासः विशेष्यः। घनीभूतं विशेषणं रुधिरं विशेष्यः। भयेन अभिभूतं भयाभिभूतम्। उस समय उस स्त्री का हृदय भय से युक्त, श्वास गतिहीन, खून गाढ़ा था। युगवत् दीर्घः स कालः निर्जीवितया इव तया कथञ्चिन्नीतः परमेश्वरस्य प्रार्थनापरया।
युगवत् अव्ययः दीर्घः अकारान्तः पुल्लिङ्गः दीर्घशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनं कालः अकारान्तः पुल्लिङ्गः कालशब्दः प्रथमा विभक्तिः एकवचनं निर्जीवितया आकारान्तः स्त्रीलिङ्गः निर्जीविता शब्दः तृतीया विभक्तिः एकवचनम् इव अव्ययः तया सर्वनामस्त्रीलिङ्गः तत् शब्दः तृतीया विभक्तिः एकवचनं कथञ्चित् अव्ययः नीतः अकारान्तः पुल्लिङ्गः नीतशब्दः प्रथमा विभक्तिः एकवचनं परमेश्वरस्य अकारान्तः पुल्लिङ्गः परमेश्वरशब्दः षष्ठी विभक्तिः एकवचनं प्रार्थनापरया आकारान्तः स्त्रीलिङ्गः प्रार्थनापरा शब्दः तृतीया विभक्तिः एकवचनं युग के समान वह लंबा समय उसके द्वारा निर्जीवित के समान किसी प्रकार परमेश्वर की प्रार्थना से बिताया गया। यदा समाप्तं तद् भोजनं तदा बिलं प्राविशत् लीलया ताडितोऽसौ सर्पः। यदा अव्ययः समाप्तम् अकारान्तः नपुंसकलिङ्ग समाप्तशब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं भोजनम् अकारान्तः नपुंसकलिङ्ग भोजनशब्दः प्रथमा विभक्तिः एकवचनं तदा अव्ययः बिलम् अकारान्तः नपुंसकलिङ्ग बिलशब्दः द्वितीया विभक्तिः एकवचनं प्राविशत् प्रपूर्व विषप्रवेशने धातुः लङ्लकार प्रथमपुरुषः एकवचनं लीलया आकारान्तः स्त्रीलिङ्गः लीलाशब्दः तृतीया विभक्तिः एकवचनं ताडितः अकारान्तः पुल्लिङ्गः ताडितशब्दः प्रथमा विभक्तिः एकवचनं असौ सर्वनामपुल्लिङ्ग अदस् शब्दः प्रथमा विभक्तिः एकवचनं सर्पः अकारान्तः पुल्लिङ्गः सर्पशब्दः प्रथमा विभक्तिः एकवचनं समाप्तं तत् विशेषणे भोजनं विशेष्यः असौ विशेषणं सर्पः विशेष्यः। जब वह भोजन समाप्त हुआ तब लीला से मारा गया वह सांप बिल में प्रवेश किया। कुमारः पात्राणि गृहीत्वा आश्रमम् आगच्छन् मात्रा मध्ये मार्गं सानन्दम् आलिङ्गितः। कुमारः अकारान्तः पुल्लिङ्गः कुमारशब्दः प्रथमा विभक्तिः एकवचनं पात्राणि अकारान्तः नपुंसकलिङ्गः पात्रशब्दः द्वितीया विभक्तिः बहुवचनं गृहीत्वा अव्ययः आश्रमम् अकारान्तः पुल्लिङ्गः आश्रमशब्दः द्वितीया विभक्तिः एकवचनं आगच्छन् तकारान्तः पुल्लिङ्गः आगच्छत् शब्दः प्रथमा विभक्तिः एकवचनं मात्रा ऋकारान्तः स्त्रीलिङ्गः मातृशब्दः तृतीया विभक्तिः एकवचनं मध्ये मार्गम् अकारान्तः पुल्लिङ्गः मध्ये मार्गशब्दः द्वितीया विभक्तिः एकवचनं सानन्दम् अव्ययः आलिङ्गितः अकारान्तः पुल्लिङ्गः आलिङ्गितशब्दः प्रथमा विभक्तिः एकवचनं आगच्छन् विशेषणं कुमारः विशेष्यः। कुमार पात्रों को लेकर आश्रम को आते हुए बीच मार्ग में माता के द्वारा आनंद के साथ आलिंगित किया गया। अश्रुपातैः सा नंदनम आपादशीर्षम अस्नापयत्। अश्रुपातैः अकारान्तः पुल्लिङ्गः अश्रुपातशब्दः तृतीया विभक्तिः बहुवचनं सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं नंदनम अकारान्तः पुल्लिङ्गः नन्दनशब्दः द्वितीया विभक्तिः एकवचनम् आपादशीर्षम् अकारान्तः पुल्लिङ्गः आपादशीर्षशब्दः द्वितीया विभक्तिः एकवचनम् अस्नापयत् श्ना शौचे धातुः निजन्त लङ्लकार प्रथमपुरुषः एकवचनं। वह आंसुओं के द्वारा पुत्र को पैर से सिर तक नहलाया। उरगस्य विषबाधा ननु प्रक्षालिता इव तया आत्मजस्य शरीरात्। उरगस्य अकारान्तः पुल्लिङ्गः उरगशब्दः षष्ठी विभक्तिः एकवचनं विषबाधा आकारान्तः स्त्रीलिङ्गः विषबाधा शब्दः प्रथमा विभक्तिः एकवचनं ननु अव्ययः प्रक्षालिता आकारान्तः स्त्रीलिङ्गः प्रक्षालिता शब्दः प्रथमा विभक्तिः एकवचनम् इव अव्ययः तया सर्वनाम स्त्रीलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनम् आत्मजस्य अकारान्तः पुल्लिङ्गः आत्मज शब्दः षष्ठी विभक्तिः एकवचनं शरीरात् अकारान्तः नपुंसकलिङ्ग शरीरशब्दः पंचमी विभक्तिः एकवचनम्। उसके द्वारा मानो अपने पुत्र के शरीर से सांप के विष की बाधा
धो दी गई हो, ऐसे। इति एकविंशः पाठः।